अद्य अधिकांशाः संस्कृतशिक्षकाः प्राध्यापकाः संस्कृतेन भाषणं कर्तुं लेखितुं न शक्नुवन्ति इति एषा स्थितिः किमर्थम् इति भवतां कुतूहलं स्यात्। गतशताधिकवर्षेभ्यः संस्कृतस्य या पाठनपद्धतिः आसीत् वैदेशिकी पद्धतिः अनुवादमाध्यमेन अन्यभाषामाध्यमेन नियमानां द्वारा भाषाशिक्षणस्य पद्धतिः विधिः तेन कारणेन अद्य एषा दुरवस्था आगता। अद्य देशे विद्यमानाः सर्वे अपि संस्कृतशिक्षकाः तस्याः व्याकरण अनुवादविधेः द्वारा शिक्षिताः जनाः सन्ति। अतः इदानीम् अस्माभिः सर्वैः अपि एतदर्थं प्रयत्नः करणीयः यत् संस्कृतशिक्षकाः संस्कृतछात्राः सर्वे अपि संस्कृतेन भाषणस्य अभ्यासं कुर्युः इति। सरलमानकसंस्कृतेन सर्वे यदि भाषणस्य प्रारम्भं कुर्वन्ति तर्हि अवश्यमेव सर्वेषामपि भाषाभ्यासः स्वल्पेन एव कालेन भवितुमर्हति। तदर्थं महान् प्रयासः आवश्यकः इति नास्ति, केवलं भाषाप्रयोगस्य अभ्यासः करणीयः। सर्वः अपि संस्कृतशिक्षकः सहजतया शुद्धतया सरलतया सुन्दरतया च संस्कृतेन भाषणसमर्थः भवेत्। सर्वः अपि संस्कृतछात्रः अपि एवं भाषणसमर्थः भवेत्, अभिव्यक्तिसमर्थः भवेत् इति तत्र प्रयत्नः करणीयः। तदर्थं पाठनविधिपरिवर्तनं करणीयं। सरलमाध्यमेन सरलभाषया भाषणमाध्यमेन भाषाशिक्षणं करणीयम्।